ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजननी प्रमाणय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्यै ॐ नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः जलवेणुगोपाल दत्तात्रेय ओम राम दत्तात्रेय नमः। ओम श्रीकृष्णाय ओम नमो नारायणाय। संकष्टनाशन विष्णुस्तोत्रम। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिता सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवावुतुः नमो मत्स्यकूर्मादीनानास्वरूपैः सदा भक्तकार्योद्यतायातिहन्त्रे विधात्रादिस्ते सर्गस्थिते ध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु नमो मत्स्यकूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायातिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्य शरण्याय तस्मै नतस्मो नतात्मः। नमो दैत्यसन्तापितामत्यदुःखाचलध्वंसदम्भोलये विष्णवीते भुजङ्गे शतल्पे शयानाय ज्ञानार्कचन्द्राग्नेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टै पीड्यते कृपया हरे इति पद्मपुराणे पृथु नारद संवादे संकष्टनाशन विष्णुस्तोत्रं सम्पूर्णम्। ओम श्री विष्णवे नमः। ओम नमो नारायणाय। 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 श्रीनिवास विद्या मंत्राः। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः सहस्रशीर्षा पुरुषः सहस्राट् सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलं ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं पुरुष ये वेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वसेव तत्त्वस्येशानः यदग्निनातिरोहति अस्य पूर्वं रथमध्याम् अस्तिनादप्रबोधिनीं प्रियं देवीमुपह्वये हेमा देवीर्दुषताम्
श्रीर्मा देवी धृतशुतशताम् एतावानश्च महिमाम् अतो जायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि कांसोऽस्मिता हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तत्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येका भवात् पुनः ततो विश्वजग्क्रामत् शासनानशने अभि चन्द्रां प्रभासां यशसा ज्वलन्तीं प्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां वृणे तस्माद्विराडय जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमदो पुरः आदित्यवर्णी तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्याङ्गलक्ष्मी तत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीद्यसीदाज्यां ग्रीष्मयेद्मशरर्दविः उपैतुमां देवसखकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सप्तास्यासन् परिदयः गृहे सप्तसमिधकृताः देवायज्ञं तन्वानाम् अबध्नं पुरुषं पशुं वृत्तिपाशामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुत मे गृहात् तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रियं तस्माद्यज्ञात् सर्वहुतः अमृतं वृषभं पृषदाज्यं पशोस्याब्जचक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये मनसः काममागोतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीशेतां यशः तस्माद्यज्ञातः सर्वहुतः रुचः सामानि जज्ञिरे चन्दागुंसि जिज्ञे जज्ञिरे तस्मात् यदुस्तस्मादजायत कर्दमेन प्रजाभूता मयि सम्भव कर्दमा यं वासय मे कुले मातरं पद्ममालिनीं तस्मादश्व अजायन्त एकेशो भयादतः गावोह जज्ञिरे तस्माज्ञाता अजावयः आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले यत्पुरुषं यददु कथिता व्यकल्पयन् मुखं किमस्य कौ बाहुरूपादा उच्येते आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवघ ब्रह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत आर्द्रां यःखरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवहः
चंद्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत काम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्याम् दास्योऽस्यान् विन्ध्येयं पुरुषानकं नाभ्याकाशीदन्तरिक्षं शेष्णोद्यौ समवर्ततां पद्म्यां भूमिं दिशः प्रोत्रोतात् तदा लोकागुंह कल्पयन् श्रीनारायण कवचं कृष्णपक्षे सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् तभूमिं विश्वतो हृत्वा अत्यतिष्ठद्दशाङ्गुलम् हिरण्यवर्णां धरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह पुरुषैरेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषाना यदन्येनातिरोहति कामव आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्ध्येयं गामस्वं पुरुषाननं पुरुषानघम् एतावानस्य महिमा आतो जायागुश्च पुरुषः पादोस्य विश्वभूतानि त्रिपादस्यामृतं दिवि अश्वपूर्वं रथमध्यं गस्तिनाथ प्रबोधिनीं प्रियं देवीमुपह्वये श्रीर्मा देवी दुःसां त्रिपादो मूर्धत उदयेत् पुरुषः पादोस्येहा भवात् पुनः ततो विश्वव्यक्रामत् शासनानशनेऽभि कंसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियम् तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमि मधोपुरः चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रेयं लोके देवदुष्टामुदारां तां पद्मीमीं चरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणीं यत्पुरुषेण हविषा देवा यज्ञमतन्वतां वसनो अस्यासीदासीराज्यं ग्रीष्मयेद्मशरद्दविः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य बलानि तपसा नुदन्तु मायान्तरायाश्च वाचा लक्ष्मी सप्तास्यासन् परिदया त्रिसप्तवसमिदकृताः देवा यद्यज्ञं तन्वानाम् आभग्नां पुरुषं पशुम् उपैतु मां देवसखकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतेन देवा अयजन्तः आद्या ऋषयश्च ये हृत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयां जगम् अभूतिमसमृद्धिश्च अर्वां निर्मुनिरुद्धमे गृहात् अस्माद्यज्ञातमोहुतः अमृतं पृषदाज्यं पशोंश्चक्रे वायव्यान् हरण्यान् ग्राम्याश्च ये गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रियं तस्माद्यज्ञात् सर्वभूतः रुचः सामानि जज्ञिरे अन्दागुंसि युज्यरे तस्मात् यजुस्तस्मादजायत मनसः कामकमापूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीतां सहितां वरः श्रेतां यशः तस्मादश्व अजायन्त एकेतो भयादतः गावोह जज्ञिरे तस्मात् ज्ञात अजावय कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीं तत्पुरुषं यदुःखलिता व्यकल्पयन् मुखं किमस्य कौ बाहु कावोरोपादावुच्येते आपसृजन्तु दिग्गाने चिक्लेशवसमे गृहे
नित्यदेवीं मातरं श्रियं वासय मे कुले ब्रह्मणोऽस्य मुखमासीत् बाहुराजिन्यकृतऊरु ददस्य यद्वैश्यः पद्मागुं शूद्रो जायतः आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणद्वायुरजायत आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवगां नाभ्य आसीदन्तरिक्षं कृष्णोद्यौ समवर्तितः पद्म्यां भूमिर्दिश श्रोत्रास्तथा लोकागुम् अकल्पयन् आं म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्यां विन्द्रेयं पुरुषानघम् इति श्री श्रीनिवास विद्यामन्त्र सम्पूर्णं लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ओम शान्ति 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 स्वस्ति।